सुप्रभातम छात्राः। मम नाम अथर्वः। भवतः नाम किम्? मम नाम पार्थः। उत्तमम्। भवतः नाम किम्? मम नाम अथर्वः। उपविशन्तु। उत्तमम्। भवतः नाम किम्? मम नाम सौरभः। उत्तमम्। नाम किम्? मम नाम हर्षः। उत्तमम्। उपविशतु। भवतः नाम किम्? मम नाम सरलः। उत्तमम्। उपविशतु। भवतः नाम किम्? मम नाम अवस्थितः। उत्तमम्। उपविशतु। भवत्याः नाम किम्? उत्तमम्। भवत्याः नाम किम्? उत्तमम्। भवत्याः नाम किम्? नाम श्राव्यः। उत्तमम्। भवत्याः नाम किम्? मम नाम उत्तमम्। भवत्याः नाम किम्? अद्यतनः पाठः अवगतः वा?